जय श्री राम नमस्कार दोस्तों हमारे सनातन धर्म में मन बुद्धि शरीर के शुद्धिकरण हेतु नित्य कर्म किए जाते हैं जिसमें नित्य स्नान संध्या पूजा अर्चना एवं स्तोत्र पाठ करते हैं नित्य स्तोत्र पठन हमारे शरीर को निरोगी बलवान और मन को शांत प्रसन्न एवं स्थिर करने की विधा है नियमित इन स्तोत्रों के उच्चारण श्रवण से हमारे आसपास का वातावरण भी शांत और प्रसन्न हो जाता है जिसका अनुभव आप जरूर करेंगे प्रभु श्री राम जी के गुणगान से श्री हनुमान जी प्रसन्न होते हैं और श्री हनुमान जी के स्तुति से श्री रामचंद्र जी भी अति प्रसन्न होते हैं इस भगवान और भक्त की जोड़ी को एकत्रित एक वंदन करने की भक्त संप्रदाय में प्रथा है भक्तों की सहूलियत के लिए श्री रामस्तुति श्री राम रक्षा स्तोत्र एवं श्री हनुमान चालीसा संकलित कर एकत्रित प्रस्तुत कर रही हूँ कृपया आप इसका जरूर लाभ उठाएं। श्री रामस्तुति ये श्री राम नवमी विजयादशमी सुंदरकांड रामचरितमानस मानस कथा श्री हनुमान जन्मोत्सव और अखंड रामायण के पाठ में प्रमुखता से वाचन की जाने वाली वंदना है श्रीरामचन्द्रकृपालुभजुमन हरण भवभयदारुणं नवकञ्जलोचनकञ्जमुखकरकञ्जपदकञ्जारुणम् कन्दर्प अगणित अमितच्छविनवनील निरद सुन्दरम् पट् तडित रुचि शुचि नोमि सुतावरं। भजु दीनबन्धुदिनेश दानव दैत्यवंशनिकन्दनं रघुनन्द आनन्दकन्दकोशलचन्द दशरथनन्दनम् शिरमुकुटकुण्डलतिलकचारु उदारु अङ्गविभूषणम् आजानु इति वदति तुलसीदासशङ्करशेषमुनिमनरञ्जनं मम हृदयकञ्जनि वासकुरुकामादिखलदलगञ्जनं मन, वास मन राचो सोवर सहज सुन्दर सावरो करुणानिधान सुजानशील स्नेह एहि भाति गौरी असि सहित यसहितहिय हर्षित अलि तुलसी भवानिः पूजि पुनि पुनि मन मन्दिर चलि जानी गौरी अनुकूल सिहि हर्ष मञ्जुल मङ्गल लगे रचयिता गोस्वामी जी महाराज की जय पवन सुत हनुमान की जय उमापति महादेव की जय रमापति रामचन्द्र की जय राम रक्षा स्तोत्र श्री गणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद् हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रमन्त्रजपे विनियोगः अथ ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थम् पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटा मण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसाम् महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणप्रेतं जटामुकुटमण्डितम् सासीतूर्णधनुर्बाण पाणिं नक्तं चरान्तकम् स्वलीलया जगत्रातु माविरभूतमजम् विभुं रामरक्षापठे प्राज्ञ पापग्निं सर्वकामदां मे राघव पातु भालं दशरथात्मजः कौसल्येयोदृशौ पातु विश्वामित्रः प्रियश्रुती घ्राणं पातुमखत्राता मुखं सौमित्रिवत्सलः जिह्वाविद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ तापतिः पातु हृदयं जामदग्नचित् मध्यं पातु खरध्वंसि नाभिं जाम्बवदाश्रयः सुग्रीवेशकटिः पातु सक्थिनी हनुमत्प्रभु उरू रघुत्तमः पातु रक्षः कुलविनाशकृत पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीध पातु रामोऽखिलं वपु एतां रामबलोपेतां रक्षायः सुकृती पठेत् सचिरायुसुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणः छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिपते पापै भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारये तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामं कवच स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यथा स्वप्ने राम रक्षामि तथा लिखितवान् प्राप्तः प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमांसनः प्रभु तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाञ्जिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतो भ्रातरो रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतानोरघूत्तमौ आत्तसज्जधनुष्या विशुस्पृशा वक्षयाय शुगनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथस्माकं रामः पातु स लक्ष्मणः रामो दाशरथीशूरो लक्ष्मणानुचरो बली काकुत्स्थःपुरुषः पूर्णं कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान्न पराक्रमः इत्येतानि जपे नित्यं मद्भक्तं श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोती न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्ये न ते संसारिणो नरः रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् राम रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम श्रीराम राम भरताग्रज राम श्रीराम रामरणकर्कशराम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पूरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियम् बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूथमुख्यम् श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम, राम रामेति मधुराक्षरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारम् दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मर्जनं सुखसंपदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्सदास्योऽस्मिहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरम् राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीबुधकौशिक्कविरचितं श्रीरामरक्षास्तोत्रं श्रीसीतारामचन्द्रार्पणमस्तु शुभं भवतु शुभं भवतु हनुमान् चालिसा श्रीगुरुचरणसरोजरज निज मनु मुकुरु सुधारी बरनऊ रघुबर फल जोदायफलचारी बुद्धिहीन तनु जानिके पवन कुमार बल बुद्धि विद्या देहु मोही हरहु कलेस बिकार। जय हनुमान ज्ञान सागर जय कपि सति हु लोकौ जागर बल बलधामा अंजनी पुत्र पवन सुतनामा महाबीर बिक्रम बजरंगी। कुमति निवार सुमति के संगी कंचन बरन विराज सुबेसा कानन कुंडल कुंचित केसा हाथ वज्र और ध्वजा बिराजे कांधे मुझ जनेऊ साजे शङ्करसुवन केसरी नन्दन तेजप्रताप महाजगवन्दन विद्यावान् गुणीयतिचातुर रामकाजकरिबे आतुर प्रभुचरित्र सुनिबे रसिया राम लखन सीता मन बसिया सूक्ष्म रूप धरि ही दिखावा विकट रूप धरि लंक जरावा भीम रूप असुर संहारे रामचंद्र के काज सवारे लायस जीवन लखन जियाए जी श्री रघुबीर हर लाए रघुपति की नी बहुत बढ़ाई तुम मम प्रिय भरत ही सम भाई सहस बदन तुम्ह रोज स अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनीसा नारद सारद सहित सा। जम कुबेर दिग पाल जहाते कभी को बिद कहि सके कहाते तुम उपकार सुग्री वही की धा राम मिलाय राज पद दीना तुम्हारो मंत्र विभीषण लंकेश्वर भय सब जग जाना जुगसहस्र जोजन पर भानु ताहि मधुर फल जानु प्रभु मुद्रिका मुख मुखमा जलधि जलधिलांग गए अचरज नाही दुर्गम काज जगत के जेते, सुगम अनुग्रह तुम रे ते ते राम दुआरे तुम रखवारे, हो तन आज्ञा बिनु पैसारे सब सुखल है तुम्हारी सरना रक्षक काहू को डरना आपन तेज सहारो आप लोक हाकते हाक भूत पिशाच निकट नहीं आव महावीर सुनावे नासे रोग हरे सब पीरा जपत निरन्तर हनुमत बीरा ते हनुमान छोडाव मन क्रम बचन ध्यान जो लावे सब पर राम तपस वी राजा तीन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुरनिकन्दन रामदुलारे अष्टसिद्धिनो के दाता असबरदीन जानकी माता रामरसायन तुम्हरे पासा सदा के दासा तुम्हारे भजन राम को पावे जन्म जन्म के दुख बिसरावे अंतकाल रघुबर पुर जाई, जहाँ जन्म हरि भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटै मिटै सब पीरा जो सुमिरै हनुमत बल बीरा जय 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 हनुमान गोसाु जो सत बार पाठ कर छूट ही बन्दी महा सुख होई। जो यह पढ़े हनुमान हो य सिद्धि साखी गौरीसा तुली दास सदा कीजे नाथ हृदय महडेरा नाथ हृदय महडेरा तनया सङ्कटहरण मङ्गलमूरतिरु रामलखन सीता सहित हृदय बसहु सुरभूप सियावर रामचन्द्र की जय पवन हनुमान की जय उमापति महादेव की जय रमापति रामचंद्र की जय सब संतन की जय जय जय